जय श्री कृष्ण वसुदेव सुत कऊ देवकी मदनम देवगी पर कृष्ण वंदे जगदुरु ओम श्री परमात्मने नमः श्रीमद् भगवद् गीता अथ एकादशो अध्यायः अर्जुन उवाच मदनुग्रहाय परमं गुह्यम अध्यात्म संयुक्तम् यत्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतौ विस्तरशो मया ततह कमलपत्राक्षो महात्म्यमपि चाव्ययम् एवमे तद्यथा तत्वं आत्मनाम परमेश्वर द्रष्टुम्छा ते रूपमेश्वर पुषोत्तम मनसे तक्य द्रष्टुमिति प्रभो योगेश्वर तथो मे दर्शयात्मा श्री भगवाच पश्चिमे पार्थरूपाणि शतशोऽथसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्चादित्यान् वसून् रुद्रान् अश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थैजगत्कृत्स्नम् पश्याद्य सचराचरम् मम देहे गुडाकेश यच्छान्यद्रष्टुमिच्छसि न तु शक्यसे द्रष्टुम अनेन एव स्वचक्षुषा दिव्यं ददामि ते चक्षु पश्य मे योगमहेश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमेश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरन् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयन् देवम् अनन्तो विश्वतो दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा महात्मनः तत्रैकस्थै जगत्कृत्स्णं प्रविभक्तमनेकधा अपश्यद्येवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरो माधनैञ्जयः प्रणम्य शिरसा देवं कृतञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देव देहे सर्वांस्तथा ब्रह्माणमीशं कमलासनस्थं मृशूंश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वाम् सर्वतोनन्तरूपम् नान्तन्नमद्यन्न पुनस्तमादिम् पश्यामि विश्वेश्वर विश्वरूप किरीटिनङ्गदिनैञ्चक्रिणै च राशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वान्दोर्निरीक्षम् समन्ताद्दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरम् परमवेदितव्यम् त्वमस्य विश्वस्य परम् त्वमव्ययशाश्वतधर्मगोक्तासनातनस्त्वम् पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्त शशिसूर्यनेत्रम् पश्यामि दीप्त स्वतेजसा विश्वमिदन्तपन्तम् द्यावा द्यावापृथिव्योदमन्तरम् ह्युव्याप्तन् त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतम् रूपमुग्रन्तवेदल्लोकत्रयम् प्रव्यथितं महात्मन्

रुद्रादित्या वसौ ये च साध्या विश्वेष्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षा सुरसिद्धसङ्गा वीक्षन्ते विस्मिताश्चैव सर्वे रूपम् महत्ते बहुवक्त्र नेत्रं महाबाहो दौबाहोरुपादम् बहुदरं बहुदंष्ट्राकरालम् दृष्ट्वा लोका प्रव्यथितास्तथाहम् नभःस्पृशन्दीप्तमनेकवर्णो व्याप्ताननन्दीप्तविशालनेत्रम् दृष्ट्वा हि त्वाम् प्रव्यथितान्तरात्मा दृतिन्न विन्नामि शमयञ्च विश्रो दंष्ट्राकरानि च ते मुखानि दृष्ट्वैव कालानलसन्निवानि दिशो न जाने न लभे च शर्म प्रसीदेवेश जगन्निवास अमी चत्वा नृतराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्गै भीष्मो द्रोणः सूतपुत्रस्तथा संसहास्मदीयैरपि योदमुख्यै वक्त्राणि ते त्वरमाणाविशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरु माङ्गैः यथा नदीनाम् बहोम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीरा विशन्ति विज्वलन्ति यथा यहादीप्ते जलनम पतंगा विशंति नाशा समृद्ध वेगा तथा नाशा विशंति लोकास्तवापि वक्त समृद्ध वेगा्रसमान सलोकान्ग्रा वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत् समग्रम् भासस्थो ग्राः प्रतपन्ति विष्णो आख्याहिमेको भवानुग्ररूपो नमोऽस्तु ते देववरप्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्वि लोकक्षयकृत्प्रवृत्तो लोकान् समाहर्तुमि अप्रवृत्तः भविष्यन्ति सर्वे एव प्रत्यनीकेषु योधाः तस्मात्ममुत्तिष्ठ यशो लभस्व जित्वा शत्रून्मुक्ष्वराज्यम् समृद्धम् मयैवैते निहताः पूर्वमेव निमित्तमात्रं भवसव्यसाचिन् द्रोणै च भीष्मैम् च जयत्रथम् च कर्णन् तथान्यानपि योधवीरान् मया हतांस्त्वयि जहिमाव्यतिष्ठा युध्यस्वदेतासिरे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटि नमस्कृत्वा भूय एवाह कृष्णम् सगद्गदम् वीतवीतप्रणम्य अर्जुन उवाच स्थाने ऋषि केश तव प्रकीर्त्या जगत्प्ररुष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च ते नमेरन्महात्मन् करीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवासत्वमक्षरम् सदसत् मादिदेवः पुरुषः पुराणस्त्वमस्य विश्वस्य परं वित्तासि वेत्तासि वेद्यै च परै च धामत्वया ततम् विश्वमनन्तरूप वायुर्यमोऽग्निर्वरुणः शाङ्कः प्रजापति प्रपितामहश्च नमो नमस्ते सुसहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादथ पृष्टतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वम् सर्वं समाप्नोषि ततोऽसि सर्व सखेति मत्वा प्रसवै यदुक्तम् हे कृष्ण हे यादव हे सखेति अजानतामहिमानन्तवेदम् मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनवो जनेषु एकोऽवाप्यच्युत तत्समक्षन्तत्क्षामये त्वाममप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव तस्मात् प्रणम्य कायम् प्रसादये त्वामहमीशमीड्यम् पितेव पुत्रस्य सखेव सख्यु प्रियप्रियायार्हसि देव सोढुम् अदृष्टपूर्वम् मृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपम् देवेश जगन्निवास किरीटिनङ्गलिनञ्चक्रहस्तम् इच्छामि चक्रहस्तं द्रष्टुमहन्त तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भवविश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेन रूपम् परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यै यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाध्ययनैर्न दानैर्न च क्रिया तपो तपोभिग्रैं रूप शक्य हृलोके दृष्ट्य कुर प्रवीर माते व्यच विमूभ्वार्वांगोरमी दृद् व्यपेतमिः प्रीतमनाः पुनस्तन् तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यह इत्यर्जुनम् वासुदेवस्तथोक्त्वा स्वकम् रूपं न भूयः आश्वासयाम स च भीतमेनम् भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदम् मानुषं रूपं तव सौम्यै जनार्दन इदानीमस्मि संवृत्त स चेता प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्ट्वानसि यन्म देवा अप्यस्य रूपस्य दर्शनकाङ्क्षिणः नाहं वे वेदैर्नतपसा न दानेन न शक्ये वां विदो दृष्टुं दृष्टवान् सीमायथा वक्त्यात्पन्नयां शक्यः हमे वां विदोर्जुना ध्यातुं दृष्टुं इंचतः तत्वे न प्रवेश्तुं इंच परंतपः मत परमो मत्बक ङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नामैकादशोऽध्यायः ॐ श्रीकृष्णार्पणस्तु योगेशं सच्चिदानन्दो वासुदेवं व्रजप्रियम् धर्मसंस्थापकं वीरं कृष्णो वन्दे जगद्गुरुम् श्रीकृष्ण वंदे जघ गुरु जय श्री कृष्ण चरण निज मनु मुकुरु सुधारी बरन जसु, जो तनु जानिके विमलजसु पवन कुमार बल सुमिरौ विद्या बलबुधि मोहि हरं कलेस विकार। जय हनुमान ज्यान सागर जय कपि सती राम रामदूत अतुलित बलधामा अंजनी पुत्र पवन सुतनामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन बरन विराज सुबे सा कानन कुंचित के कु हाथ विराजे कांधे सुवन के नंदन तेज प्रताप महाजगवंदन विद्यावान कुयति चातुर राम काज करि को आतुर प्रभु चरित्र को रसिया राम लखन सीता बसिया सूक्ष्म रूप धरिही दिखावा विकट रूप धरि लंक जरावा, भी असुर जरावासुरहारे राम चंद्र के काज लाय सजीवन लखन आए, श्री रघुबीर हर शिवर लाए रघुपति की नी बहुत बढ़ाई तुम मम प्रिय भरत सम भाई सहस बदन तुम रोजस गावे अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर विद पाल सके कहाँ ते तुम उपकार की नाराम मिलाय राज पद दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली रोता मधुर फल जानू प्रभु मुद्रिका मेली मुख माही गए काज जगत के जेते सुगम अनुग्रह तुम्हारे देते ते। राम दुआरे तुम रखवारे रखबारे बोतना आज्ञा बिनु पैसारे सब सुखला है तुम्हारी सरना तुम रक्षक काहू को डरना आपन तेज समारोह आपे तीनों लोक हाँकते कांपे पिशाच निकट नहीं आवे महावीर जब नाम सुनावे ना से रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जो लावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हार है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जनम जनम के दुख बिसरावे अंत काल रघुबर पुर जाई जहाँ जन्म हरि भक्त कहाय और देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल वीरा जय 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 हनुमान गोसाई कृपा करहु गुरुदेव नाई जो सद्वार पाठ कर कोई महा सुख होई, जो यह पढ़े हनुमान चलीसा, होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की जय नाथ हृदय महडेरा पवन तनय संकट हरणा रूप, राम लखन सीता सहित हृदय वसुसुरभूप सियावर रामचंद्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय